भूर्भुस्वरं भूर्भुस्वरं भूर्भुस्वरः वासरस्थो भागंस्पतिवासरयुक्तायां शुभनक्षत्राशुभयोगशुभकरणे मनानां च स्त्रितजनानां च नास्तिकजनानां द्विपादचतुष्पादप्राणकोणसमस्तभक्तकोटिन् मनोवाञ्छाफलसिद्धिसङ्कष्टर्महागणदेवतानुप्रसादफलसिद्धिद्वारा सकलसङ्कटपरिहारार्थम् उत्तरोत्तरावृदेता सिद्ध्यर्थं संकष्टर्महागणदेवता आराधन मासे मासे कर्तव्या संकष्टर्महागणदेव आराधनाख्यं कर्म करिष्ये महागणप्रार्थनं च करिष्ये तदङ्गकलिशाराधनं करिष्ये कलिशं गन्धाक्षरपरमणवत्तमुत्संहृतप्रयुक्तहस्तेनात्याद्याकलिशस्य मुखे विष्णुः कंठे रुद्रसमाश्रिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्थिताः वृक्षोत्सागराः सर्वे सप्तद्वीपावसुन्दरः ऋग्वेदो यजुर्वेदो सामवेदो धर्मणः अङ्गैः सहिताः सर्वे कलशामुसमाश्रिताः आयां देवपूजार्थं दक्षकारकाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी सरस्वती शतत्रिंशदा परिष्णया सिक्निया मरुद्धृते वितस्तया ज्येकीये अनुष्याटोमया येषु कलशेषु गङ्गादिसकलतीर्थानि आवाह्य पात्रान्तरेण कलशोदकं गृहीत्वा तदुदकेन पूजा उपकरणानि प्रोक्ष्य एवमात्मानं च सम्प्रोक्ष्य शेषजलं मिश्रस्य निर्विघ्नता सिद्ध्यर्थं महागणपति आराधनार्थं कर्म करिष्ये वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा महागणपतिं ध्यायामि ध्यानं समर्पयामि अथ श्रीसङ्कष्टरमहागणपतिदेवताभ्यो नमः आराधनाख्यं कर्म करिष्ये वमस्य श्रीसङ्कष्टरमहागणपतिदेवताभ्यो नमः ध्यायामि वं सुनीते पुनः तस्मात् चक्षुः पुनः प्राणो देवो सन्निहितो भव अवकुण्ठितो भव शान्तो भव वरदो भव सुप्रसन्नो भव यावद्भक्तजनानां च सर्वाभीष्टफलप्रदो भव स्वामी सर्वजगन्नाथ यावत्पूजावसानकं तावत् त्वं प्रीतिभावेन बिम्बे शनिं कुरु संकष्टर्महागणदेवताभ्यो नमः ॐ ह्रां ह्रीं क्रों संकष्टर्महागणदेवता वां ह्रों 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 शङ्कष्टर्महादेवज्योऽहमवज्योवाक्ष्वाग्राणुश्वासनिश्वाचरूपेण बहिरागत्य सुखेन चिरन्तिष्ठं स्वाहा असुनीते पुनरस्माच्चक्षुः पुनः प्राणो देवो आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव शान्तो भव वरदो भव सुप्रसन्नो भव यावद्भक्तजनानां च मनसाभीष्टफलप्रदो भव शङ्कष्टरमहागणपतिदेवताभ्यो नमः प्राणान् प्रतिष्ठापयामि संकष्टर्महागणपतये नमः ध्यायामि ध्यानं समर्पयामि वं भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वांशस्तनोभिः यशेम देवहितं यदायुः संकष्टर्महागणपतये नमः ध्यायामि वं असुनीते पुनरस्मात् चक्षुः पुनःप्राहिणोः देवो योगमुच्चरन्ते मृते मुयान स्वस्ति आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव शान्तो भव वरदो भव सुप्रसन्नो भव संकष्टर्महागणपतिदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि नवरत्नमयसिंहासनं समर्पयामि स्वागतं सुस्वागतं पादयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनमाचमनं समर्पयामि तपयामि स्नानम् आपोहिष्टामयो वोहातान भूज्ये ददातन महेरणाय चक्षसे यो वस्यवतमोरसस्तस्य बाजेदेहनः कुशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वत आभोजनयदाजनः संकष्टर्महागणपतिदेवताभ्यो नमः फलापकर्षणस्नानं समर्पयामि फलापकर्षणस्नानाभिषेकानन्तरं फलपञ्चामृताभिषेके विनियोगः फलपञ्चामृतदेवताभ्यो नमः ध्यानादि समस्तोपचारपूजां समर्पयामि येषु क्षीरेषु सोममावाहयामि स्थापयामि पूजयामि ओम आप्यायस्व समेतुतो विश्वतस्सो मौष्णियं भवावाजस्य संगते क्षीरेण स्नपयामि ओम आप्यायस्व समेतुते विश्वतस्सो मौष्णियं भवावाजस्य संगते क्षीरेण स्नपयामि सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमतनाय नमः सर्वभूतरमणाय नमो मनोन्मनाय नमः आवाहित श्रीसङ्कष्टरमहागणपतिदेवताभ्यो नमः गोक्षीरस्नानाभिषेकानन्तरं दिव्यधूमाग्रापयामि धूपानन्तरं प्रत्यक्षदीपं दर्शयामि निवेदनार्थे विश्वामित्रऋषिः कामधेनो स्मरामि
ओम भूर्भुवस्वः संकष्टर्महागणपतिदेवताभ्यो नमः। गोक्षीरस्नानाभिषेकानन्तरं यदा भागशः नारिकेलं निवेदयामि ॐ वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। संकष्टर्महागणपतये नमः। मङ्गलनीराजनं दर्शयामि। नीराजनानन्तरमाचमनं समर्पयामि। दिव्यपरिमलपत्रपुष्पाणि समर्पयामि। रक्षां धारयामि नमस्करोमि। इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्ष। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनोभिः यशेम देवहितं जदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आवाहितां श्रीसङ्कष्टरमहागणपतिदेवताभ्यो नमः। गोक्षीरस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। ॐ दधिक्रावण्णो अकारुषं जिष्णोरस्य वाजिनः सुरभिनो मुखाकरतु प्रण आयो गुंसितारिषतो दध्ना स्नपयामि। दधिस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यं गन्धमुद्यमः आग्रेयं सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि। धूपानन्तरम् आचमनं समर्पयामि। निवेदनार्थे विश्वामित्र ऋषिः कामधेनु स्मरामि। श्रीसङ्कष्टरमहागणपतिदेवताभ्यो नमः। दधिस्नानाभिषेकानन्तरं यथा भागशः नारिकेलं निवेदयामि। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। संकष्टरमहागणपतये नमः। दधिस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानं च करिष्ये। दधिस्नानाभिषेकानन्तरं शुद्धोदकस्नानं च करिष्ये। ओम आपोहिष्टामयो वहातान ऊर्जे दधातन महेरणाय चक्षुषे यो वस्विवतमोरसस्तस्य वाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वता आभोजनयताचनः। दधिस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। शुक्रमसेत्याज्यं शुक्रमसि ज्योतिरसि तेजोषि देवो वत्सवितोत्पुना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि। ओम शुक्रमसि ज्योतिरसि तेजोषि देवो वत्सवितोत्पुना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि। आज्यस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। आज्यस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। मधुस्नानं च करिष्ये। ॐ मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नत्सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माद्वीर्गावो भवन्तु नः। मधुना स्नपयामि। मधुस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। मधुस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानं समर्पयामि। शर्करास्नानं च करिष्ये। ॐ स्वादुपवस्य दिव्याय जन्मने स्वादुरिन्द्राय सहवेतु नाम्ने स्वादुर्मित्राय वरुणाय भाजवे बृहस्पतये मधुमागुम्मद आभ्यः शर्करास्नानं समर्पयामि। शर्करास्नानाभिषेकानन्तरं शुद्धोदकस्नानं च करिष्ये। ॐ आपोहिष्टामयो भुवहातानवूर्जे दधातन महेरणाय चक्षसे यो वस्विवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वत आपोजनयता जनः। फलोदकस्नानं च करिष्ये। ॐ या फलनीर्या अपला पुष्पाय आश्च पुष्पिणेः बृहस्पतिप्रसूतास्तान मुञ्चन्त्वगुम्मसः। ॐ या फलनीर्या
अपला पुष्पाय अश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुम्मसः फलोदकस्नानं च करिष्ये या फलनेर्या फला पुष्पाय अश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुम्मसः फलोदकस्नानं च करिष्ये ओं वनस्पतिरसोत्पन्नो गन्धः ओं या फलनेर्या फला पुष्पाय अश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुम्मसः फलोदकस्नानं समर्पयामि फलपञ्चामृतस्नानाभिषेकानन्तरं वनस्पतिरसोत्पन्नो गन्धाद्गन्धमुद्यमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि धूपानन्तरं या फलनेर्या फला पुष्पाय अश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुम्मसः नारिकेलं निवेदयामि ॐ वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा संकष्टरमहागणपतये नमः फलपञ्चामृतस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि ओम आपोहिष्टामयो वुवहतानमूर्जे ददातना महेरणाय दक्षते यो वस्यवतमोरसस्तस्य वाजे देहनः कुशतीव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वता आभोजनयता जनः आपोहिष्टावाहितश्रीसप्तस्तरमहागणपतिदेवताभ्यो नमः फलपञ्चामृतस्नानाभिषेकानन्तरं हरिगुं सर्वभूतानां तामिहोपह्वये श्रियं परिमलगन्धोदकस्नानं समर्पयामि गन्धद्वारान्दुरादर्शां नित्यपुष्टाङ्करेशने ईश्वरेगुं सर्वभूतानां तामिहोपह्वये श्रियं परिमलगन्धोदकस्नानं समर्पयामि ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते हरिद्रोदकस्नानं समर्पयामि गौरीर्मिमाय सलिलानि तक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवसे सहस्रा अक्षरा परमे व्योमन् हरिद्रोदकस्नानं समर्पयामि सचित्रचित्रं चितयन्तमस्मे किम्मा कुङ्कुम इक्कडुंदी सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रं चित्रतमं पयोदां चन्द्रं रविं पुरवीरं बृहान्तं चन्द्रचन्द्राभिः गृणते दुवस्व कुङ्कुमोदकस्नानं समर्पयामि ओं जातवेदसे सुनवामसो ममरातीयतो निदहाति वेदः स नः परषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः ओं भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिजत्राः त्रैरङ्गैस्तुष्टुवांशस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं श्रुतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्ता आदो अवपुरस्ता आदो अवोत्तरात्ता आदो अवचोद्वात्ता आदो अवाधरात्ता आदो सर्वतो मां पाहि तमन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं तैलयमेष्यते सर्वं जगदिदं तै प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारिव आपदाने त्वं देहत्रयातीतः त्वं कालत्रयातीतः
गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्त्वं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सु वरः अनादे पूर्वमुच्चारे वर्णादे तदनन्तरम् अनुस्वारः परतरः अर्धे एन्दुलसितं तारेण रुद्धं एतत्तवमनुस्वरूपं दकारोर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानम् संहिता संदेह सैषा गणेश विद्या गणकऋषिः गायत्री छन्दः श्रीमहागणपतिर्देवता वन्दं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं भाषमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते एत्पुरुषात् परम् एवं ध्यायहि यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः संकष्टरमहागणपतिदेवताभ्यो नमः फलपञ्चामृतस्नानाभिषेकानन्तरम् ओम मदावाहिता श्री संकष्टर महागणपतिदेवताभ्यो नमः महाभिषेकानन्तरम् आराधनाख्यं कर्म करिष्ये ओम अभिवस्त्र अन्वशनान्यरुषोऽभिषदिके पूजमानः अभिचन्द्राभिस्तवेनो हिरण्यभ्यस्वानिद्रो देव सोम वस्त्रार्थं पुष्पाणि समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्य हिदं पुरस्तात् आयुष्यमुग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः पवीतार्थं पुष्पाणि समर्पयामि श्रीखण्डं चन्दनं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यतां दिव्यपरिमळ गन्धान्धारयामि आयने ते परायणे दूर्वारोहन्त पुष्पिणेः ततास्य पुण्डरीकाणि समुद्रस्य गृहायिमे अलङ्करणार्थे अक्षतानि समर्पयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते हरिद्राचूर्णं समर्पयामि सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रं चित्रतमं पयोदां चन्द्रं रयिं पुरवीरं बृहान्तं चन्द्रचन्द्रागुणिते ध्वस्व कुङ्कुमचूर्णं समर्पयामि माल्यातेन भुवन्देने मालित्यानि प्रभो मया हितानि पूजार्थं पुष्पाणि प्रतिगृह्यतां पुष्पमालिकां समर्पयामि अथ एकविंशतिपत्रपूजां च करिष्ये ओं गणाधिपाय नमः ओं उमापुत्राय नमः उमापुत्राय नमः ओं गजाननाय नमः ओं हरसूनवे नमः ओं भवक्त्राय नमः ओं विकटाय नमः ओं विनायकाय नमः ओं कपिलाय नमः ओं भवप्रियाय नमः ओं देवेशाय नमः ओं वटवे नमः ओं सुरपतये नमः ओं फालचन्द्राय नमः ओं हेरम्बाय नमः ओं एकदन्ताय नमः ओं शूर्पकर्णाय नमः ओं सुरार्चिताय नमः ओं पाशाङ्कुशधराय नमः ओं गणाधिपतये नमः अत्र पूजां समर्पयामि अथ एकविंशते ओं दुर्वायुग्मपूजां च करिष्ये गणाधिपाय नमः दुर्वायुग्मं समर्पयामि उमापुत्राय नमः दुर्वायुग्मं समर्पयामि अघनाशनाय नमः दुर्वायुग्मं समर्पयामि एकदन्ताय नमः दुर्वायुग्मं समर्पयामि इववक्त्राय नमः दुर्वायुग्मं समर्पयामि ओं विकट ओं दुर्वायुग्मं समर्पयामि मूषकवाहनाय नमः दुर्वायुग्मं समर्पयामि ओं कुमारगुरवे नमः दुर्वायुग्मं समर्पयामि शूर्पकर्णाय नमः दुर्वायुग्मं समर्पयामि सर्वसिद्धिप्रदाय नमः दुर्वायुग्मं समर्पयामि विघ्नराजाय नमः दुर्वायुग्मं समर्पयामि द्वैमातराय नमः दुर्वायुग्मं समर्पयामि हेरम्बाय नमः दुर्वायुग्मं समर्पयामि लम्बोदराय नमः दुर्वायुग्मं समर्पयामि सुमुखाय नमः दुर्वायुग्मं समर्पयामि कपिलाय नमः दुर्वायुग्मं समर्पयामि विकटाय नमः दुर्वायुग्मं समर्पयामि विघ्नराजाय नमः दुर्वायुग्मं समर्पयामि बालचन्द्राय नमः दुर्वायुग्मं समर्पयामि सुरराजाय नमः दुर्वायुग्मं समर्पयामि संकष्टरमहागणपतये नमः दुर्वायुग्मपूजां समर्पयामि ओं गणाधिपाय नमः पादौ पूजयामि उमापुत्राय नमः जानने पूजयामि ईशपुत्राय नमः पूर्वं पूजयामि सर्वसिद्धिप्रदाय नमः कटिं पूजयामि एकदन्ताय नमः पृष्ठं पूजयामि गजाननाय नमः नाभिं पूजयामि सुमुखाय नमः वक्षस्थलं पूजयामि विकटाय नमः मुखं पूजयामि विघ्ननाशाय नमः
दन्तं पूजयामि हेरम्बाय नमः नासिकां पूजयामि सुरराजाय नमः कर्णौ पूजयामि वटवे नमः नेत्रे पूजयामि अक्वाहनाय नमः उदरं पूजयामि पालचन्द्राय नमः पालचन्द्रललाटं पूजयामि द्वैमातृकाय नमः शिरः पूजयामि सुरार्चिताय नमः सर्वाण्यङ्गानि पूजयामि अथ अष्टोत्तरशतदिव्यनामावळि पूजां च करिष्ये ॐ विनायकाय नमः ओं गजाननाय नमः ओं गणाध्यक्षाय नमः ओं विघ्नराजाय नमः ओं विनायकाय नमः ओं द्वैमातुराय नमः ओं द्विमुखाय नमः ओं प्रमुखाय नमः ओं सुमुखाय नमः ओं कृतिने नमः ओं सुप्रदीपाय नमः ओं सुखनिधये नमः ओं सुराध्यक्षाय नमः ओं गुजरारिघ्नाय नमः ओं महागणपतये नमः ओं मान्याय नमः ओं महाकालाय नमः ओं महाबलाय नमः ओं हेरम्बाय नमः ओं लम्बजठराय नमः ओं रस्वग्रीवाय नमः ओं महोदराय नमः ओं मदोत्कटाय नमः ओं महावीराय नमः ओं मन्त्रिणे नमः ओं मङ्गलस्वराय नमः ओं प्रमथाय नमः ओं प्रथमाय नमः ओं प्राज्ञाय नमः ओं विघ्नकर्ते नमः ओं विघ्नहन्त्रे नमः ओं विश्वनेत्रे नमः ओं विराट्पतये नमः अखिलाण्डकोटिब्रह्माण्डनायकस्य आवाहित श्रीसङ्कष्टमहागणपतिदेवताभ्यो नमः अग्निमीले पुरोहितं यज्ञस्य देवमुत्विजं होता आरमरत्नदातमं हरि ओं स्वस्ति देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य आवाहित श्रीसङ्कष्टमहागणपतिदेवताभ्यो नमः सामवेदप्रिया सामवेदसेवामुदारय अग्न आयाहि वीतये गुणानो हव्यदातये निहोता सत्यपर्युषे हरि ओं स्वस्ति देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य आवाहित श्रीसङ्कष्टमहागणपतिदेवताभ्यो नमः अधर्वणवेदप्रिया धर्वणसेवामुदारय भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभिर्यत्राः हिरेरङ्गैस्तुष्टवामृस्तनोभिः यशेम देवहितं यदायुः हरि ओं स्वस्ति देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य आवाहित श्रीसङ्कष्टमहागणपतिदेवताभ्यो नमः गणस्य ॐ भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभिर्यत्राः हिरेरङ्गैस्तुष्टवामृस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदः स्वस्ति नस्ताः ओम शांति आवाहित संकष्टमहागणपतिदेवताभ्यो नमः चतुर्वेदपारायण समर्पयामि स्वस्ति मंत्रार्थफलान्तोण गुणवन्तो तथास्तु अस्मिन् दिवसे आचरिता संकष्टमहागणपति पंचामृताभिषेकपूर्वक आराधनो संकष्टमहान् सुप्रीदास प्रसन्नो वरदो भूत्वा आगमिदासमस्तभक्तजनानां च सेवाकर्तॄणां च भगवद्भक्तानां च आलयस्थापकानां च राष्ट्रपालकानां च देशपालकानां च अस्मिन् प्रदेशे समस्तवैष्णवान् च संकष्टमहागणपतिस्तु स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिमहीषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकान् समस्ताः सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु अथ उत्तरमङ्गलनीराजनं च करिष्ये चुंदा तिरेच ना आतो नयेन्द्रक्षुमन्तं चित्रं ग्राभं संगृहाय महाहस्ते दक्षिणेन विस्माहित्वा आतु विपूर्वं तुविदेशं तुविमहं तुविमात्रमवोभिः गहित्वा आतु देवानमस्ता आसो वित्सन्तं देवताभ्यो नमः वेदोक्तमङ्गलनीराजनं दर्शयामि नीराजनानन्तरमाचमनं समर्पयामि दिव्यपरिमलपत्रपुष्पाणि समर्पयामि रक्षां नमस्करोमि
महाराजाय नमः। यो वेदानो स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यत्परः स महेश्वरः। वेदोक्तमन्त्रपुष्पं समर्पयामि। पुनः पूजाञ्च करिष्ये। क्षत्रं समर्पयामि। चामराभ्यां वेचयामि। नृत्यं दर्शयामि। गीतं श्रावयामि। वाद्यं घोषयामि। आन्धोलिकमश्वारोहणं गजारोहणं रथारोहणं भक्तोपचार शक्तोपचार मानसोपचार